हरि ओम आनो भद्रा क्रतवो जन्तु विषवतो धवदासो अपरीतास उद्भिदा देवानो जता सदमिद्विते असन्नवरा युवो रक्षितारो दिवे देवानां भद्रा सुमतिर्जो जतां देवाना गुमरातिरभिनो निवर्तताम् देवाना गुंसकयामुपासे धीमा वायं देवान आयु प्रतिरन्तु जीवसे तन्वोर्वयानि विदाहु माये वयं भगं मित्रमधितिन्दक्षमजरिताम् अर्जमणं वरुणगुं सोममस्विना सरस्वतीनाः सुभगामयस्करत् तन्नो वातो मायो भुवातु भेकजं तन्माता पृथिवे तद्वेताद्योः तद्ग्राभाणः सोमसुतो मायो भुवस्तादसवीना शृणुतं दृष्ण्या जुवां तामीशानं जगतस्तस्थुगस्व ध्येयं जिण्वमवसे हुमहे वयं भूखानो जता वेदसमसद्वृते रक्षिता पायुरदब्धाः स्वस्तये स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूकाभिषवा वेदाः स्वस्ति नस्तारिक्षो अरिष्ठानेमेः स्वस्ति नो बृहस्पतिर्दधातु बृहदसवामरुतः कृष्णे मातरः शुभञ्जावानो विदते खुजगमायाः मानवः सौरचक्षसो विषवेन देवा अवसागमन्निह भद्रं कर्णेभिः शृणुयामदेवा भद्रं पश्येमाक्षबृजजतराः स्थिरैरङ्गैस्तुष्टो वाग्भिर्वसे माहिदेवाहिदञ्जदायोः सदमिन्नु शरदो अन्तिदेवा जतरानस्ततरा जरसन्तनूनाम् पुत्रासो जतरा पितरो भवन्ति मानो मदीयारिरिखतायुर्गन्तोः आदित्रिद्यौरादितिरन्तरिक्षमादितिर्माता स पिता स पुत्रः विषवे देवा अदितिः पञ्चजना अदितृजातमदितृजनितवं द्यौः शान्तिरन्तरिक्षगं शान्तेः पृथिवे शान्तिरापः शान्तिरोखधयः शान्तेः वनस्पतयः शान्तिर्विषवे देवाः
शान्तिर्ब्रह्म शान्तेः सर्वज्ञं शान्तेः शान्तिरेव शान्तेः क्षमा शान्तिरेधि यतो यतः समीहसे ततो न अभयं कुरुशन्नः कुरुप्रजाभ्यो वयन्नः पशुभ्यः बालिकेन मानयति कश्चन सजस्तवाकः शुभदरिकां काम्बेलवासिनीं हरिः ॐ।